ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा। ॐ ऐं ह्रीं श्रीं दुं उत्तिष्ठ गुरुसिगिं सवसि भयं मे समुपस्थितं यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा।
ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा
ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा
ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा
ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा ॐ ऐं ह्रीं श्रीं दुम् उत्तिष्ठ पुरुषिगिं सवसि भयं मे समुपस्थितम् यदि शैक्यम् अशक्यं वा धन्मे भगवती समय स्वाहा